ब्रह्म योग अर्जुन उवाच किं तब्रह्म किम कर्म पुषोत्तम अधित अधि कि अधि अद्यज्ञ कथम पोत्र देहेस्धुसूदन प्रया भावोद्भवकरः विसर्गः कर्म सञ्ज्ञितः अधिभूतम् क्षरो भावः पुरुषश्चाधिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम् वर अन्तकाले च मामेव स्मरन्मुक्त्वा मुक्त्वा कलेवरम् यः प्रयाति याति नास्त्यत्र संशयः यम् यम् वापि स्मरन् भावम् त्यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु शु। मामनुस्मरयुध्य च मय्यर्पितमनो बुद्धिः मामे संशयः अभ्यासयोगयुक्तेन चेतसा नान्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन् कविम् पुराणमनुशासितारम् समनुस्मरेद्यः सर्वस्य धातारमचिन्त्यरूपम् आदित्यवर्णं तमस प्रयाणकाले मनसाचलेन भक्त्या युक्तो योगबलेन चैव भ्रुवोर्मध्ये प्राणमावेश्य सम्यक् सतम् परं पुरुषमुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यतयो वीतरागाः यदिच्छन्तो ब्रह्मचर्यं चरन्ति ते पदं सङ्ग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनोहृतिनिरुध्य च मूर्ध्

ब्रह्मणो विदुः रात्रिम् युगसहस्रान्ताम् ते हो रात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्त्यहरागमे रात्र्यागमे प्रलीयन्ते तत्रैवाव्यक्तसञ्ज्ञके भूतग्रामः स एवायम् भूत्वा परस्तस्मात्तु भावोऽन्यः अव्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तोक्षर इत्युक्तः वृत्तिगि प्रयाताया वक्ष्यारतर्षभ अग्निज्योतिर शुक्ल षरायण त्र प्रयाता ब्रह्म ब्रह्म विदो जना कृष्णः रात्रिस्त जगतः शाश्वते मते एकयात्यनावृत्तिम् अन्यया वर्तते पुनः नैते स्मृती पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत् प्रदिष्टम् ेति तत् विदित्वा योगी परम् स्थानमुपैति चाद्यम् ओम् तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे अक्षरब्रह्मयोगो